त्रयोदशोऽध्यायः Departure of Dhritarashtra and his wife Gandhari for the forest at the instance of Vidura. सूत उवाच विदुरस्तीर्थयात्रायां मैत्रेयादात्मनो गतिं ज्ञात्वा गादस्तिनपुरं तया वाप्तविवित्सितः यावत् कृतवान् प्रश्नान् क्षता कौशारवाग्रतः जातैकभक्तिर्गोविन्दे तेभ्यश्चोपररामः तं बन्धुमागतं दृष्ट्वा धर्मपुत्रसहानुज धृतराष्ट्रेयोत्सुश्च सोऽथशार्द्वतः पृता गान्धारी द्रौपदी ब्रह्माण्ड सौभद्रा चोदरा कृपी अन्याश्च पाण्डोर्ज्ञातय ससुतास्त्रियः प्रत्युजग्मुर्प्रहर्षेण प्राणं तन्वैवागतम् अभिसङ्गम्य विधिवत् परिष्वङ्गभिवादनै मुमुचु प्रेमबाष्पौगं विरहौत्कण्ठ्यकातरा राजा तमर्ह याञ्चक्रे कृतासनपरिग्रहं तं भुक्तवन्तं विश्रान्तमासीनं सुखमासने प्रश्रयावन्तो राजप्राह तेषां शृण्वताम् युधिष्ठिर उवाच अपि समस्तनो युष्मत् पक्षच्छायासमेधितान् द्विषाज्ञार्दे मोचिताय यत्स मातृका कयावृत्या वर्तितं वशश्चरद्भिक्षितिमण्डलं तीर्थानि क्षेत्रमुख्यानि सेवतानिह भूतले भवद्विधा भागवता तीर्थभूतस्वयं विभो तीर्थि कुर्वन्ति तीर्थानि स्वान्तस्तेन गदाभृता अपि न सुहृदस्तात् बान्धव कृष्णदेवता दृष्ट्वा श्रुता वा यदव स्वपुर्यां सुखमासते इत्युक्ते धर्मराजेन सर्वं समवर्णयत् यथानुभूतं क्रमशो विनायदुकुलक्षयम् नन्वप्रियं दुर्विषहं नृणां स्वयमुपस्थितं नावेदयत् सकुर्णो दुःखितान् द्रष्टुमक्षमः कञ्चित् कालमतावात्सीत् स्वकृते देववत्सुकम् भ्रातुर्ज्येष्ठस्य श्रेयस्कृत् सर्वेषां प्रीतिमावहन् भद्रयर्मादण्डं यतावदकारिषु यावद्दृधार शूद्रत्वं शापाद्वर्षशतं यमः युधिष्ठिरो लब्धराजो दृष्ट्वा पौत्रं कुलन्धरं भ्रातृर्भिर्लोकपालाभैर्मुमुदे परया श्रियम् एव गृहेषु सक्तानां प्रमत्तानां तदिहया अत्यक्रामदविज्ञात कालपरमदुस्तरः विदुरस्तधिप्रेत्य धृतराष्ट्रमभाषत राजन्निर्गम्यतां शीघ्रं पश्येदं भयमागतं प्रतिक्रिया न यस्यः कुतश्चित् कर्हिचित् प्रभो स एव भगवान् काल सर्वेषां न समागतः येन चैवाभिपन्नोऽयं प्राणै प्रियतमैरपि जनः सद्यो वियुज्येत किमुत्तान्तैर्धनादिभिः पितृभ्रातृसुहृत्पुत्रा हतास्ते विगतं वय आत्मजरया ग्रस्तः परगेहमुपाससे अहो महीयसी जन्तोर्जीविताशायया भवान्
भीमपर्वजितं पिण्ड मादते गृहपालवत् अग्निर्निसृष्टो दत्तश्च गरोदाराश्च दूषिता ऋतं क्षेत्रं धनं येषां तद्दत्तैरसुभिः कियत् तस्यापि तव देहोऽयं कृपणस्य जिजीविषो परैत्यनिर्जतो जीर्णो जरया वाससि इव गतस्वार्थमिमं देहं विरक्तो मुक्तबन्धनः अविज्ञागतिर्जह्यात स वैदिरौदाह्यत यस्वकात् परतो वेह जात निर्वेद आत्मवान् हृदि कृत्वा हरिं गेहात् प्रव्रजे च नरोत्तम आतोऽधीचिं दिशं यातु स्वैरज्ञातगतिर्भवान् इतोर्वाक्यप्रयासः काला पुंसां गुणविकर्षणः एवं राजा विदुरेणानुजेन प्रज्ञा चक्षुर्बोधिता जमीढ चित्वा स्वेषु स्नेहपाशान्द्रिडिम्नो निश्चक्राम भ्रातृ सन्दर्शिता त्वा पतिं प्रयान्तं सुलभस्य पुत्री पतिव्रता चानुजगाम साध्वी हिमालयं न्यस्तदण्डः प्रहर्षं मनस्विनामिव सत्सम्प्रहारः अजातशत्रुकृतमैत्रो हुताग्निर्विप्रान् नत्वा तिलगो भूमि रुक्मैः गृहं प्रविष्टो गुरुवन्दनाय न चापश्यत् पितरौ सौबलीं च तत्र सञ्जयमासेनं पप्रचोद्विगमानस गावल्गणे क्व नस्तातो वृद्धो हीनश्च नेत्रयो अम्बा च हतपुत्रार्ता पितृव्यः क्व गतः सुकृत् अपि मय्यकृतप्रज्ञे हतबन्धुसभार्यया आशं समानशमलं गङ्गायं दुःखितोपतत् पितर्युपरतो पाण्डौ सर्वान् सहृदशिशून् आरक्षतां व्यसनतः पितृव्यौ क्व गतावितः सूत उवाच कृपया वैकल्व्या सूतो विरहकर्षितः आत्मेश्वरमचक्षाणो न प्रत्याहतिपीडितः विमृज्याश्रूणि पाणिभ्यां विष्टभ्यात्मानमात्मना अजातशत्रुं प्रत्युचे प्रभोपादवनुस्मरन् सञ्जय उवाच नाहं वेद व्यवसितं पित्रोर्वकुलनन्दन गान्धार्या वा महाबाहो मुषितोऽस्मि महात्मभिः अथ जगाम भगवान् नारदः सहतुं बुरुः प्रत्युत्थायाभिवाद्याः सानुजोऽभ्यर्चयन्निव युधिष्ठिर उवाच नाहं वेद गतिं पित्रोर्भगवान् क्व गतावितः अम्बा वा हतपुत्रार्था क्व गता च तपस्विनी कर्णधारैवापारे भगवान् पारदर्शकः अथा बभाषे भगवान् नारदो मुनिसत्तम मा कञ्चन शुचो राजान् यदीश्वरवशं जगत् लोकासपाला यस्येमे वहन्ति बलिमीशितो संयुनक्ति भूतानि स एव वियुनक्ति च यथा गावो नसि प्रोता स्तन्त्यां बद्धा स्वधामभिः वाक्यतन्त्यां नामभिः बद्धा वहन्ति बलिमीशितो
यथा क्रीडोपस्काराणां संयोगविगमाविह इच्छया क्रीडितुस्यातं तथैवेशे च यानृणां यन्मनस्ये ध्रुवं लोकं ध्रुवं वा न चोभयं सर्वथा न हि शोच्यास्ते स्नेहादन्यत्र मोहजात् तस्माजह्यङ्गवैकल्व्यमज्ञानकृतमात्मनः कथं त्वनाथकृपणा वर्तेरंस्ते च मां विना कालकर्मगुणादीनो देहोऽयं पाञ्चभौतिकः कथमन्यांस्तु गोपायेत् सर्पग्रस्तो यथा परम् अहस्तानि सहस्तानाम् अपदानि चतुष्पदां पल्गोनि तत्र महतां जीवो जीवस्य जीवनं तदिदं भगवान् राजन् एक आत्मा त्मनां स्वदृक् अन्तरोऽन्तरो भाति पश्यतं माययोरुदाम् सोऽयमद्य महाराज भगवान् भूतभावन कालरूपोऽवतीर्णोऽस्यामभावाय सुरद्विषां निष्पादितं देवकृत्यम् अवशेषं प्रतीक्षते तावद्यूयमवक्षेत्वं भवेद्यावदिहेश्वर धृतराष्ट्रसह भ्रात्रा गान्धार्या च स्वभार्यया दक्षिणेन हिमवत् ऋषि नामाश्रमं गतः स्रोतोभिः सप्तभिर्या वै स्वर्धूनि सप्तदा व्यदात् सप्तानां प्रीतये नाना सप्तस्रोतप्रचक्षते स्नात्वानुवसनं तस्मिन् हुत्वा चाग्निन्यताविधि अभक्ष्य उपशान्तात्मा च स आस्ते विगतैशन जितासनो जितश्वास प्रत्याहृतषडिन्द्रियः हरिभावनया ध्वस्त रजसत्वतमोमलः विज्ञानात्मानि संयोज्य क्षेत्रज्ञे प्रविलाप्यतं ब्रह्मण्यात्मानमाधारे घटाम्बरमिवाम्बरे ध्वस्तमाया गुणोदर्को निरुद्धकरणाशयः निवर्तिताखिलाहार आस्ते सानु रिवाचलः तस्यान्तरायो मैवाभो सन्न्यस्ता किल कर्मणः स वा अद्यतनाद् राजान् परतः पञ्चमेहनि कलेवरं हास्यति स्वं तच्च वस्मि भविष्यति दह्यमानेऽग्निभिर्देह पत्युपत्नी सहोटजे बहिः स्थिता पतिं साध्वी तमग्निमनुवीक्ष्यति विदरस्तु तदाश्चर्यं निशाम्य कुरुनन्दन हर्षोकयुतस्तस्माद् गता तीर्थ निषेवकः इत्युक्त्वा तारुहत् स्वर्गं नारद सह तम्बुरुः युधिष्ठिरो वचस्तस्य हृदि कृत्वा जहाचुचः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे नैमिषोपाख्याने 13 अध्यायः।